सर्वेभ्यो नमो नमः। आप सभी लोगों का काव्यामृतम इस आमुख पटल पर हार्दिक स्वागत एवं अभिनंदन है। पुनः आप लोगों के समक्ष श्रीमद् भागवत महापुराण द्वितीय स्कंध दशम अध्याय की पारायण श्रृंखला में पुनः समुपस्थित हैं। प्रकृत इस अध्याय में भागवत के 10 लक्षण जो होते हैं, उन 10 लक्षणों का निरूपण इस अध्याय में किया गया है। आइए पारायण श्रृंखला को प्रारंभ करते हैं। श्री शुक उवाच अत्र सर्गो विसर्गश्च स्थानं पोषणमूतयः मन्वन्तरेशानुकथा निरोधो मुक्तिराश्रयः दशमस्य विशुद्ध्यर्थं नवानामिह लक्षणं वर्णयन्ति महात्मानः श्रुतेनार्थेन चाञ्जसा भूतमात्रेन्द्रियधियां जन्मसर्ग उदाहृतः ब्रह्मणो गुणवैषम्याद् विसर्गः पौरुषस्मृतः स्थितिर्वैकुण्ठविजयः पोषणं तदनुग्रहः मन्वन्तराणि सद्धर्म ऊतयः कर्मवासनाः अवतारानुचरितं हरेश्चास्यानुवर्तिनां शतामीश कथाः प्रोक्ता नानाख्यानोपबृंहिताः निरोधोष्यानुशयनम् आत्मनः सह शक्तिभिः मुक्तिर्हित्वान्यथा रूपं स्वरूपेण व्यवस्थितिः आभासश्च निरोधश्च यतश्चाध्यवसीयते स आश्रयः परं ब्रह्म परमात्मेति शब्दते योऽध्यात्मिकोऽयं पुरुषः शोषावेवाधिदैविकः यस्तत्रो भयविच्छेदः पुरुषो ह्याधिभौतिकः एकमेकतराभावे यदा नोपलभामहे तृतयं तत्र यो वेद स आत्मा स्वाश्रयाश्रयः पुरुषोऽण्डं विनिर्भिद्य यदासौ स विनिर्गतः आत्मनो यनमन्वीक्षन् नपोस्राक्षीच्छुचिः शुचिः तास्ववात्सीत् स्वसृष्टासु सहस्र परिवत्सरान् तेन नारायणो नाम यदापः पुरुषोद्भवाः द्रव्यं कर्म च कालश्च स्वभावो जीव एव च यदनुग्रहतः सन्ति न सन्ति यदुपेक्षया एको नानात्वमन्वीक्षन् योगतल्पात् समुत्थितः वीर्यं हिरण्मयं देवो मायया व्यसृजत्रिधा अधिदैवमथाध्यात्मम् अधिभूतमिति प्रभुः यथैकं पौरुषं वीर्यं त्रिधा भिद्यत तच्छृणु अन्तः शरीर आकाशात् पुरुषस्य विचेष्टतः ओजः सहो बलं जज्ञे ततः प्राणो महानसुः अनुप्राणन्ति यं प्राणाः प्राणन्तं सर्वजन्तुषु अपानन्तमपानन्ति नरदेवमिवानुगाः प्राणेन क्षिपता क्षुत्रिड् अन्तरा जायते प्रभोः पिपाशतो जक्षतश्च प्राङ्मुखं निरभिद्यत मुखतस्तालुनिर्भिन्नं जिह्वा तत्रोपजायते ततो नानारसो जज्ञे जिह्वया योऽधिगम्यते विवक्षोर्मुखतो भूम्नो वह्निर्वाग्व्याहृतं तयोः जले वै तस्य सुचिरं निरोधा समजायत नासिके निरभिद्येतां दोदूयति नभस्वती तत्र वायुर्गन्धवहो घ्राणो नसि जिघृक्षतः यदात्मनि निरालोकम् आत्मानं च दिदृक्षतः निर्भिन्ने ह्यक्षिणी तस्य ज्योतिश्चक्षुर्गुणग्रहः बोध्यमानस्य ऋषिभिः आत्मनस्तज्जिघृक्षतः कर्णौ च निर्भिद्येतां
दिशः श्रोत्रं गुणग्रहः वस्तुनो मृदुकाठिन्य लघुगुरुवोष्णशीतताम् जिघ्रीक्षतस्त्वं निर्भिन्ना तस्यां रोममहीरुहाः तत्र चान्तर्बहिर्वातस्त्वचा लब्धगुणो वृतः हस्तौ रुरुहतुस्तस्य नानाकर्म चिकीर्षया तयोस्तु बलमिन्द्रश्च आदानमुभयाश्रयम् तयोस्तु बलमिन्द्रश्च आदानमुभयाश्रयम् गतिं जिगीषतः पादौ रुरुहातेऽभिकामिमाम् पदभ्यां यज्ञः स्वयं हव्यं कर्मभिः क्रियतेन्द्रभिः निरभिद्यत शिष्णो वै प्रजानन्दामृतार्थिनः उपस्थ आसीत् कामानां प्रियं तदुभयाश्रयम् उत्सृशिक्षोर्धातुमलं निरभिद्यत वैगुदं ततः पायुस्ततो मित्र उत्सर्ग उभयाश्रयः आशिश्रिप्सोः पुरः पुर्या नाभिद्वारमपानतः तत्रापानस्ततो मृत्युः पृथकत्वमुभयाश्रयम् आदित्सोरन्नपानानाम् आसन् कुक्ष्यन्त्रणाडयः नद्यः समुद्राश्च तयोः तुष्टिः पुष्टिस्तदाश्रये निदिध्याशोरात्मायां हृदयं निरभिद्यत निदिध्याशोरात्ममायां हृदयं निरभिद्यत ततो मनसः ततश्चन्द्रः संकल्पः काम एव च त्वक्चर्ममांसरुधिर मेदो मज्जास्थिधातवः भूम्यप्तेजोमयाः सप्त प्राणो व्योमाम्बुवायुभिः गुणात्मकानीन्द्रियाणि भूतादिप्रभवा गुणाः मनः सर्वविकारात्मा बुद्धिर्विज्ञानरूपिणी एतद्भागवतो रूपं स्थूलं ते व्याहृतं मया मह्यादिभिश्चावरणैरष्टभिर्बहिरावृतम् अतः परं सूक्ष्मतमम् अव्यक्तं निर्विशेषणम् अनादिमध्यनिधनं नित्यं वाङ्मनसः परम् अमूनि भगवद्रूपे मया ते अनुवर्णिते उभे अपि न गृह्णन्ति माया सृष्टे विपश्चितः सवाच्यवाचकतया भगवान् ब्रह्मरूपधृक् नामरूपक्रिया धत्ते सकर्मा कर्मकः परः प्रजापतीन् मनून् देवान् ऋषीन् पितृगणान् पृथक् सिद्धचारण गन्धर्वान् मिद्राद्रासुरगुह्यकान् किन्नराप्सरसो नागान् सर्पान् किं पुरुषोरगान् मातृरक्षः पिशाचाश्च भूतप्रेतविनायकान् कूष्माण्डोन्मादवेतालान् यातुधानान् गृहानपि खगान् मृगान् पशून् वृक्षान् गिरीन्द्रपसरीसृपान् द्विविधाश्चतुर्विधा येन्ये जलस्थल नभौकशः कुशला मिश्राः कर्मणां गतयस्त्विमाः सत्त्वं रजस्तम इति तिस्रः सुरनृणारकाः तत्राप्येकैकशो राजन् विद्यन्ते गतयस्त्रिधा यदेकैकतरोऽन्याभ्यां स्वभाव उपहन्यते स एवेदं जगद्धाता भगवान् धर्मरूपधृक् पुष्णाति स्थापयन् विश्वं तिर्यं नरसुरात्मभिः ततः कालाग्निरुद्रात्मा यत्सृष्टमिदमात्मनः सन्नियक्षति कालेन घनानीकमिवानिलः इत्थं भावेन कथितो भगवान् भगवत्तमः नेत्थं भावेन हि परं दृष्टुमर्हन्ति सूरयः नास्य कर्मणि जन्मादौ परस्यानुविधीयते कर्तृत्वप्रतिषेधार्थं माययारोपितं हि तत् अयं तु ब्रह्मणः कल्पः सविकल्प उदाहृतः विधि साधारणो यत्र सर्गाः प्राकृतवैकृताः
परिमाणं च कालस्य कल्पलक्षणविग्रहं यथा पुरस्ताद् व्याख्यास्ये पाद्यं कल्पमथो शृणु। शौनक उवाच यदाहनो भवान् श्रुत छत्ता भागवतोत्तमः चचार तीर्थानि भुवस्त्यक्त्वा बन्धून् सुदुस्त्यजान् कुत्र कौशारवेस्तस्य संवादोऽध्यात्मसंसृतः यद्वा भगवांस्तस्मै पृष्टस्तत्त्वमुवाचः ब्रूहि नस्तदिदं सौम्य विदुरस्य विचेष्टितं बन्धुत्यागनिमित्तं च तथैवागतवान् पुनः। श्रुत उवाच राज्ञा परीक्षिता पृष्टो यदवोचन्महामुनिः तद्वो विधास्ये शृणुत राज्ञाः प्रश्नानुसारतः इति श्रीमद्भागवते महापुराणे वैयासिक्यामष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थानुवर्णनं नाम 10मोऽध्यायः। हरिः ओं तत्सत्। धन्यवादाः।